श्री गणेश स्तोत्रम श्री गणेशाय नमः। पंचदेवा उवाच नमस्ते वक्रतुंडाय त्रिनेत्रं ददते नमः चतुर्भुजाय देवाय पाशांकुशधराय च लंबोदर नमस्तुभ्यं नाभिशेषाय ते नमः महते चैकदंताय शूर्पकर्णाय ते नमः सिंदूरारुणदेहाय रक्तवर्णधराय च महाकायाय सूक्ष्माय गणेशाय नमो नमः सिद्धिबुद्धियुतायैव विभूति सहिताय च चिंतामणिधरायैव तथा चिंतामणे नमः अव्यक्ताय परेशाय परेशांच परायते मनोवाणी विहीनाय विघ्नेशाय नमो नमः नाना मायाधरायैव मायिनां मोहकारिणे हेरंबाय नमस्तुभ्यं ब्रह्मणां पतये नमः दर्शयस्व निजं रूपं भक्तेभ्यः प्रीतिदायकं सनाथाहि वयन्तेन सर्वनाथाय ते नमः स्तुवतांतु परः प्रादुरासिद्देवो गजाननः तं दृष्ट्वा दण्डवत् सर्वे प्रणता भक्तिभावतः तानुत्थाप्य स्वयं धुण्डीर्वचनं चेदमब्रवीत् स्तोत्रेण भावितो देवा प्रीतो वो नात्र संशयः यः पठे स्तोत्रमेतद्वै स मे मान्यो भवेत् सुरः वाञ्छितं पूरयिष्याम्यं ते मे सायुज्यमाप्नुयात् शृणुध्वं मे वचो रम्यं मा गर्वं कुरुत प्रियः भवन्तो मददीनाश्च कलांशानात्र संशयः क्रीडार्थं निर्मिता सर्वे स्पर्धमानाः परस्परं किमर्थ मनसि भ्रान्ता जाता पूर्णात्मका अपि श्राव्यं ज्ञानरहस्यं यन् मदीयन्तेन भावितः सदा मोह विनिर्मुक्ता भवितारश्च मत्समा।